संस्कृत भाषा शिक्षण में एक बार फिर आपका हार्दिक स्वागत है। पूर्व पाठों में हमने द्वितीय विभक्ति के बारे में सारी जानकारी प्राप्त की है। इस पाठ में हम तृतीय विभक्ति के बारे में जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे सर्वेषां स्वागतम्। पूर्वतन पाठेषु वयं द्वितीय विभक्ति विषये सम्यक् ज्ञानं प्राप्तवन्तः। शब्दानां द्वितीय विभक्ति रूपाणि कीदृशानि भवन्ति इति ज्ञातवन्तः। तद्विषये अभ्यासमपि पर्याप्तमात्रेण कृतवन्तः। अस्मिन् पाठे वयं तृतीय विभक्ति विषये अधिकम् अभ्यासं कुर्मः। सुधाखण्डः। सुधाखण्डः अहं लिखामि। अहं सुधाखण्डेन लिखामि। दण्डः अहं दण्डेन दर्शयामि। दण्डेन दर्शयामि। चमसः। चमसः अहं चमसेन खादामि। न खादामि, चमसेन खादामि। कङ्कतम् अहं कङ्कतेन केशप्रसादनं करोमि। तालः कुञ्चिका। अहं कुञ्चिकया तालम् उद्घाटयामि। कुञ्चिकया तालम् उद्घाटयामि। माला। मालया सरस्वतीम् अलङ्करोमि। मालया अलङ्करोमि। दूरवाणी। अहं दूरवाण्या सम्भाषणं करोमि। हरि ओम्, कुशलं वा? अस्तु, धन्यवादः। दूरवाण्या सम्भाषणं करोमि। कर्तरी। अहं कर्तर्या कर्तयामि। दण्डेन। दण्डेन। कङ्कतेन। मालया। लेखन्या। एतानि सर्वाणि तृतीया विभक्ति रूपाणि। एतेषाम् अभ्यासं वयं पूर्वतन पाठेषु कृतवन्तः एव। तथापि इदानीं पुनः स्मरणार्थम् एकवारं तृतीया विभक्ति रूपाणि वयं वदामः। अहं शब्दं वदामि, भवन्तः तृतीया विभक्ति रूपं वदन्तु। यथा अहं दण्डः इति वदामि, भवन्तः दण्डेन इति वदन्तु। दण्डः दण्डेन। हस्तः हस्तेन। पादः पादेन। मस्तकं मस्तकेन। चमसः चमसेन। पुस्तकं पुस्तकेन। नगरं नगरेण। मित्रं मित्रेण। माला मालया। लता लतया। सीता सीतया। मापिका मापिकया। संचिका संचिकया। लेखनी लेखन्या। अंकनी अंकन्या। कर्तरी कर्तर्या। कूपी कूप्या। नलिनी नलिन्या। बहु समीचीनं। भवन्तः तृतीया विभक्ति रूपाणि सम्यगेव जानन्ति। इदानीं
तृतीया विभक्ति रूपाणाम् उपयोगं कृत्वा अस्माभिः वाक्यानि वक्तव्यानि। भवन्तः एकम् एकं वाक्यं वदन्तु। भवती आरम्भं करोतु, एकं वाक्यं वदतु। अहं दण्डेन ताडयामि। समीचीनम्। बालकः सुधाखण्डेन लिखति। उत्तमम्। अहं लेखन्या लिखामि। अहं स्यूतेन पुस्तकम् आनयामि। सः मस्तकेन नमति। मस्तकेन नमति। उत्तमम्। अहं हस्तेन भोजनं करोमि। अहं पुष्पेण पूजां करोमि। उत्तमम्। अहं चमसेन पायसं पिबामि। भवान् वदतु। सः बाणेन मृगं मारयति। उत्तमम्। अहं मुखेन वदामि। समीचीनम्। अहं हस्तेन दर्शयामि। फेनकेन वस्त्रं प्रक्षयति। फेनकेन वस्त्रं प्रक्षालयति। पुनः। फेनकेन वस्त्रं प्रक्षालयति। स्थालिकया ओदनम् आनयामि। स्थालिकया ओदनम् आनयामि। दूरवाण्या सम्भाषणं करोमि। उत्तमम्। अहं चमसेन फलं खादामि। अहं कन्दुकेन क्रीडामि। बहु समीचीनम्। दण्डेन, कङ्कतेन, मालया, लेखन्या एतानि सर्वाणि तृतीया विभक्तौ एकवचनरूपाणि। वयम् एतानि रूपाणि सम्यक् ज्ञातवन्तः। इदानीं बहुवचनरूपाणि अपि जानीमः। यथा सुधाखण्डः, सुधाखण्डाः। अहं सुधाखण्डेन लिखामि। अहं सुधाखण्डैः लिखामि। सुधाखण्डैः लिखामि। सुधाखण्डेन, सुधाखण्डैः। अहं सरस्वतीं पूजयामि। पुष्पेण सरस्वतीं पूजयामि। पुष्पाणि। अहं पुष्पैः सरस्वतीं पूजयामि। पुष्पैः पूजयामि। पुष्पेण, पुष्पैः। पत्रं, पत्रेण पूजयामि। पत्रैः पूजयामि। भक्ताः शिवं पत्रैः पूजयन्ति। पत्रं, पत्रैः। चमसः, चमसेन, चमसैः। चषकः, चषकेण एकवचने, चषकैः बहुवचने। कङ्कतेन, कङ्कतेन केशं प्रसादयामि। जनाः कङ्कतैः केशप्रसादनं कुर्वन्ति। कङ्कतेन, कङ्कतैः। इदानीम् अहं शब्दान् वदामि। तृतीया एकवचनरूपं वदामि, भवन्तः बहुवचनरूपं वदन्तु। पादेन, चमसेन, चषकेन, दण्डेन, पुस्तकेन, कलशेन, घटेन, हस्तेन, कर्णेन, स्यूतेन, पात्रेण, मित्रेण, दण्डेन बहुवचने, दण्डैः। कङ्कतेन किं भवति बहुवचने वदन्तु? कङ्कतैः। अकारान्त पुल्लिंग शब्दानां तृतीया बहुवचन रूपाणि एवं भवन्ति। दण्डैः,
हस्तैहि पादैहि अकारांत नपुंसकलिंग शब्दानामपि तृतीया विभक्ति बहुवचन रूपाणि एवं भवन्ति कंकतैहि पुस्तकैहि मस्तकैहि एवं रूपाणि भवन्ति। अब आप जान गए होंगे कि साधनवाचक शब्दों का तृतीया विभक्ति होती है। अकारांत पुल्लिंग और नपुंसकलिंग शब्दों का तृतीया विभक्ति एक वचन में हस्तेन पुस्तकेन ऐसे रूप होते हैं और बहुवचन में हस्तैहि पुस्तकैहि ऐसे होते हैं। हस्तेन पुस्तकेन हस्तैहि पुस्तकैहि। स्त्रीलिंग शब्दानां रूपाणि एवं भवन्ति कुञ्चिका कुञ्चिकया तालम् उद्घाटयामि कुञ्चिकाः कुञ्चिकाभिः तालम् उद्घाटयामि कुञ्चिकाभिः तालम् उद्घाटयामि। गंधवर्तिका गंधवर्तिकया पूजयामि गंधवर्तिकाभिः पूजयामि गंधवर्तिकाभिः पूजयामि। गंधवर्तिकया एकवचनं गंधवर्तिकाभिः बहुवचनम्। एवमेव मालया मालाभिः। कर्तरी अस्ति कर्तर्या कर्तयामि कर्तरीभिः कर्तयामि कर्तर्या कर्तरीभिः। लेखन्या लिखामि लेखनीभिः लिखामि अंकन्या अंकनीभिः। अतः आकारांत शब्दानां बहुवचन रूपाणि एवं भवन्ति मालया मालाभिः। वदन्तु मालया मालाभिः। ईकारांत शब्दानां तृतीया बहुवचन रूपं लेखनीभिः एवं भवन्ति लेखन्या लेखनीभिः। इदानीम् अहं केषाञ्चित् आकारान्त ईकारान्त शब्दानां तृतीया विभक्तौ एकवचन रूपं वदामि भवन्तः बहुवचन रूपं वदन्तु। यथा कुञ्चिकया कुञ्चिकाभिः। वदन्तु कुञ्चिकया कुञ्चिकाभिः स्थालिकया स्थालिकाभिः मापिकया मापिकाभिः छुरिकया छुरिकाभिः संचिकया संचिकाभिः नासिकया नासिकाभिः शाटिकया शाटिकाभिः मालया मालाभिः रसनया रसनाभिः लेखन्या लेखनीभिः। वदन्तु लेखन्या लेखनीभिः अंकन्या अंकनीभिः कूप्या कूपीभिः मार्जन्या मार्जन्याभिः मार्जन्याभिः न पुनः वदन्तु मार्जन्या मार्जनीभिः घट्या घटीभिः सख्या सखीभिः दर्व्या दर्वीभिः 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 द्रोण्या द्रोणीभिः। आकारांत स्त्रीलिंग शब्दों का तृतीय या विभक्ति एक वचन में सीतया राधया ऐसे रूप होते हैं और इकारांत स्त्रीलिंग शब्दों का लेखन्या पार्वत्या ऐसे रूप होते हैं और बहुवचन में सीता भी राधा भी ऐसे रूप होते हैं। सीतया राधया सीता भी राधा भी। इदानीम् एतानि रूपाणि भवन्तः सम्यक् ज्ञातवन्तः। इदानीं तृतीया विभक्ति बहुवचन रूपाणि उपयुज्य भवद्भिः वाक्यानि वक्तव्यानि। यथा
एषः मंजुनाथः मंजुनाथः दन्तैः चर्वति मंजुनाथः दन्तैः चर्वति एतादृशानि वाक्यानि वक्तव्यानि भवती एकं वाक्यं वदतु माता शाखेन पचति शाकैः बहुवचन रूपं वदतु वदतु माता शाकैः पचति उत्तमम् भक्तः पुष्पैः पूजयति समीचीनम् बालकाः कन्दुकैः क्रीडन्ति उत्तमं भवती सखी मालाभिः अलङ्करोति अहं स्यूतैः वस्तूनि आनयामि बहु समीचीनं भवान् वदतु जनाः दण्डैः ताडयन्ति उत्तमम् सः इष्टिकाभिः भित्तिनिर्माणं करोति इष्टिकाभिः इष्टिकाभिः भित्तिनिर्माणं करोति अश्वा पादैः सञ्चरति अश्वः पादैः सञ्चरति पुनः वदतु अश्वः पादैः सञ्चरति ते चमसैः खादन्ति वयम् इदानीम् एकं सुभाषितं शृणुमः पापान् निवारयति योजयते हिताय पापान् निवारयति योजयते हिताय गुह्यं निगूहति गुणान् प्रकटीकरोति आपद्गतं च न जहाति ददाति काले सन्मित्रलक्षणमिदं प्रवदन्ति सन्तः पापान् निवारयति योजयते हिताय गुह्यं निगूहति गुणान् प्रकटीकरोति आपद्गतं च न जहाति ददाति काले सन्मित्रलक्षणमिदं प्रवदन्ति सन्तः अस्मिन् सुभाषिते सुभाषितकारः सन्मित्रलक्षणं वदति उत्तमं मित्रं कीदृशं व्यवहारं करोति इति अत्र वर्णितम् अस्ति सन्मित्रम् अस्मान् पापात् निवारयति वयं यथा पापकार्यं न कुर्यामः तथा निवारयति एवमेव योजयते हिताय उत्तमानि कार्याणि एव वयं यथा कुर्यामः तथा नियोजयति एवमेव गुह्यानि निगूहति यदि अस्माकं केऽपि लोपाः सन्ति न्यूनताः सन्ति ताः सः निगूहति गुणान् प्रकटीकरोति अस्माकम् उत्तमान् गुणान् सर्वत्र श्रावयति आपद्गतं न जहाति यदि वयं कामपि आपदं प्राप्नुमः तदा सन्मित्रम् अस्मान् न त्यजति ददाति काले यदा आवश्यकं भवति तदा एव किमपि ददाति एवं एतानि सर्वाणि अपि सन्मित्रस्य लक्षणानि सन्ति वयं भाग्यवशादेव एतादृश सन्मित्राणि प्राप्नुमः खलु सुभाषित का अर्थ पाप कर्मों से परावृत करना, हित कर्मों में नियुक्त करना, किसी की गुप्त बातों को प्रकट नहीं करना, गुणों का वर्णन करना, संकटों से घिरे हुए आदमी को नहीं छोड़ना और समय पर मदद करना, यही सन्मित्रों के लक्षण है। ऐसा सज्जन कहते हैं। अहम् इदानीम् एकां कथां वदामि सावधानेन शृण्वन्तु रामायणस्य कालः रामः वानरसैन्येन सह
समुद्रतीरम् आगतवान् आसीत्। ततः लङ्कां प्रति सेतुनिर्माणं करणीयमासीत्। नलस्य नीलस्य च मार्गदर्शने वानराः सर्वे सेतुनिर्माणे मग्नाः आसन्। सर्वेपि वानराः शिलाखण्डम् आनीय समुद्रे क्षिपन्ति स्म। तत्पूर्वं ते एकं कार्यं कुर्वन्ति स्म। शिलायाः उपरि राम नाम लिखित्वा शिलाखण्डं समुद्रे क्षिपन्ति स्म। राम नाम सहिताः शिलाः समुद्रे अनुलग्नाः सन्तः तथैव तिष्ठन्ति स्म। एवमेव सर्वे कपयः मिलित्वा सेतुनिर्माणं कुर्वन्तः आसन्। श्रीरामचन्द्रः लक्ष्मणेन सह तत्र स्थित्वा कपीनां कार्यस्य परिशीलनं कुर्वन् आसीत्। तदा श्रीरामस्य मनसि एकः विचारः आगतः। सर्वेपि कपयः एतावत् कार्यं कुर्वन्तः सन्ति, अहं किमर्थं वृथा कालं यापयामि, अहमपि एतेषां साहाय्यं करोमि इति चिन्तितवान्। तत्पश्चात् तस्य मनसि अन्या एका जिज्ञासा उत्पन्ना। सर्वे वानराः शिलानाम् उपरि स्वस्य नाम लिखित्वा समुद्रे क्षिपन्ति। अहं यदि शिलां समुद्रे क्षिपामि किं भवेत्? सः स्वजिज्ञासाया उपशमनार्थं ततः किञ्चित् दूरं गतवान्। तत्र गत्वा दृष्टवान्, दूरे वानराः सर्वे दृश्यन्ते स्म। रामः इतोपि किञ्चित् अग्रे गतवान्। परितः सर्वत्र दृष्टवान्, कोऽपि मां न पश्यति इति निर्णयं कृतवान्। अनन्तरम् एकं शिलाखण्डं स्वीकृतवान्, शनैः समुद्रसमीपं गतवान्। अनन्तरं समुद्रमध्ये शिलाखण्डं सः क्षिप्तवान्, स्वहस्ततः त्यक्तवान्। अहो आश्चर्यं! सः शिलाखण्डः जले निमग्नः अभवत्। श्रीरामस्य महत् आश्चर्यम् अभवत्। पुनः सः अन्याम् एकां शिलां स्वीकृतवान्, जले स्थापितवान्। इदानीमपि सा अपि शिला जले निमग्ना अभवत्। श्रीरामस्य महत् आश्चर्यम् अभवत्। कोऽपि मां दृष्टवान् वा इति सः परितः दृष्टवान्। तदा तेन लक्षितं यत् आञ्जनेयः पार्श्वे एव स्थित्वा हसन् अस्ति। श्रीरामः तदा संकोचेन आञ्जनेयं पृष्टवान्, आञ्जनेय, भवान् कदा अत्र आगतवान् इति। अहं तदानीमेव आगतवान् इति आञ्जनेयः उक्तवान्। इत्युक्ते भवान् सर्वं दृष्टवान् इति पृष्टवान् रामः। अहं सर्वं दृष्टवान् इति आञ्जनेयः उक्तवान्। श्रीरामस्य अत्यन्तं संकोचः अभवत्। सः आञ्जनेयम् उक्तवान्, आञ्जनेय, तर्हि एवं भवतु, इदानीम् अत्र यत् प्रवृत्तं तद् अन्यं कमपि न वदतु इति उक्तवान्। परन्तु आञ्जनेयः उक्तवान्, भगवन्, अहं तथा न करोमि, अहम् एतं विषयं सर्वत्र वदामि इति। तद् श्रुतवतः रामस्य कोपः एव आगतः। आञ्जनेय, किं भवान् एवं करोति? मम अवमाननं कर्तुम् इच्छति इति कोपेन सः पृष्टवान्। नहि नहि भगवन्, एषः प्रसङ्गः भवतः महिमानमेव वर्णयति इति आञ्जनेयः उक्तवान्। तत् कथम् इति रामः कुतूहलेन आञ्जनेयस्य मुखमेव दृष्टवान्। आञ्जनेयः तस्य प्रणामं कृत्वा उक्तवान्,
एतस्य अर्थः एवमस्ति, भवान् यं परित्यजति तस्य पतनं सर्वथा निश्चितमेव, तस्य रक्षणम् अन्यः कोऽपि कर्तुं न शक्नोति। भवान् यं परित्यजति तस्य पतनं सर्वथा निश्चितम्। भवान् शिलां परित्यक्तवान्, अतः सा शिला निमग्ना अभवत्। एषः एव अस्य प्रसङ्गस्य अर्थः इति। तद् श्रुत्वा श्रीरामः अपि सन्तुष्टः अभवत्। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ अब ये पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।